रामेत गोकुलगते प्रमदा प्रसक्ते हूतानुपेत यमुनादमने मदान्धे स्वैरं समारमति सेवकवादमूढो दूतं न्ययुङ्क्त तव पौण्ड्रक वासुदेवः नारायणो हमवतीर्णैहास्मि भूमौ दत्से किल त्वमपि मामकलक्षणानि उत्सृज्यतानि शरणं व्रजमामिति त्वां दूतो जगाद सकलैर्हसितः सभायां दूते तया तवति यादव सैनिकस्त्वं यातो ददर्शि तव वपुः किल पौण्ड्रकीयं तापेन वक्षसि कृताङ्गमनल्पमूल्यश्रीकौस्तुभं मकरकुण्डलपीतचेलं कालायसं निजसुदर्शनमस्य तोस्य कालानलोत्करकिरेण सुदर्शनेन शीर्षं च कर्तितममर्दित चास्य सेनां तन्मित्रकाशिपशिरोऽपि च कर्तकार्ष्यां जाट्येन बालकगिरापि किलाहमेव श्रीवासुदेव इति रूढमधिश्चिरं सह सायुज्यमेव भवदैक्यधिया गतोऽभूत् को नाम कस्य सुकृतं कथमित्यवेयात् काशीश्वरस्य तनयोत सुदक्षिणाख्यः सर्वं प्रपूज्य भवते विहिताभिचारः कृत्यानलं कमपि बाणरणादिभीतैः भूतैः कथञ्चन वृतैः सममभ्यमुञ्चत् तालप्रमाणचरणाम् अखिलं दहन्तीं कृत्यां विलोक्य चकितैः कथितोऽपि पौरैः द्युतोत्सवे किमपि नो चलितो विभो त्वं पार्श्वस्थमासु विससर्जितकालचक्रम् अभ्यापदत्यमिददाम्नि भवन्महास्त्रे हाहेति विधृतवती खलु घोरकृत्या रोषासु दक्षिणमदक्षिणषेष्टितं तं पुप्लोषचक्रमपि काशीपुरीम् अदाक्षीत् स खलु विविधो रक्षो गाते कृतोपकृतिः पुरा तव तु कलया मृत्युं प्राप्तुं तदा खलतां गतः नरकसचिवो देशक्लेशं सृजन्नगरान्तिके झटिति हलिनायुध्यन् नग्धापपात तलाहतः साम्भं कौरव्यपुत्री हरणनियमितं सान्त्वनार्थी कुरूणां यादस्तद्वाक्यरोषोत् धृतकरिनगरो मोचयामास रामः ते घात्या पाण्डवेयैः इति यदुभृतनां नामुचस्त्वं ददानीं तं त्वां दुर्बोधलीलं पवनपुरपते तापशान्त्यै निषेवे सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।